ओम श्री गणेशाय नमः। श्री अघोर कवचम्। अस्य श्री अघोर कवचस्य महाभैरव ऋषिः अनुष्टुप् छन्दः श्री कालाग्निरुद्रो देवता शं बीजं श्याम शक्तिः शं कीलकं श्री अघोर विद्या सिद्ध्यर्थं कवच पाठे विनियोगः। अघोरेभ्यो तघोरेभ्यो घोर घोरतरेभ्यः सर्वतः सर्व सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ओम अघोरो मे शिवः पातु श्री मे घोरो ललाटकं श्रींघोरो मे वतां नेत्रे क्लींघोरे मे वताच्छति स्वतरेभ्यो वातांगडोक्षि नानां पातु सर्वतः शं मुखं पातु मे सर्वो घोरः सर्वो वातांगमण्डलं घोरेश्च मे ताति स्कन्धो हस्तो ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वो प्रज्वलरूपेभ्यो नाभिं मे घोररुभृत् शीर्षं मे शूलपाणिश्च कुह्यं रुद्रः सदावतु कटिं मे मृतमूर्तिश्च मेणे व्यानीलकण्ठकः उरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः जंगे त्रिलोचनः पातु गुल्फो याज्ञरूपवान् अघोरोघ्री च मे पातु पातु मे घोरभैरवः पादादिमूर्धपर्यन्तं घोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान् मे घोरभैरवः प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः आग्नेयामग्निरव्यानां नैऋत्यां नित्यचेतनः वाव्यां रुद्ररूपो व्यादैशान्यां कालनाशनः ऊर्ध्वो व्यादुर्धरेताश्च पाताले परमेश्वर दद्दिशो सदपायाद् देवः कालाग्निरुद्रकः अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः जलार्धो वा मुखः पातु पथि मां शङ्करोऽवतु निश्चलं योगध्येयो व्यादश्यन्तं वायुरुभृत् ग्रहे सर्वः सदा पातु बहि पायावृषध्वजः सर्वतः सर्वदा पातु माम घोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि धूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्य वातान् मां घोरभैरवः घोरघोरतरेभ्यो मां पायान् मन्मथशङ्करे सर्वतः सर्वेभ्यो भोजनावसरे वतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वतः सर्वदा कालं सर्वाङ्गं सर्वभीतिषु हं यं रं लं वं शं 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 हं लं शः घोरकः अघोरास्त्राय फट् पातु अघोरो मां सभैरवः विस्मारितं च यत्स्थानं स्थलं यन्नाम वर्जितं तत्सर्वं माम घोरो व्यान् मामथा घोरः सभैरवः भार्यान् पुत्रान् सुहृद्यर्गान् कन्यां यदस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याथश्च घोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ओम श्रीं ह्रीं क्लीं सः शं पातु नित्यं मां श्री अघोरकः इदिदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदात्म्यं वाच्यं च कवचं गुह्यमीश्वरी अपृष्टव्यं स्तोत्रव्यं दिशाहीनेन मन्त्रिणाम् अधिशीताय शिष्याय पुत्राय शरजन्मने न दात्वयं न स्तोत्रवैमीत् याज्ञा मामकां शृणुः
परं श्रीमहीमानं चौषणो चाक्षुषुवर्णमः अदीक्षितो यदा मन्त्री विद्याग्रधनुः पठेदिदं शदीशित् इति गेयो मान्त्रिकः साधकोत्तमः यः पठेन् मनसा तस्य रात्रे ब्रह्ममुहूर्तके पूजाकाले निशीते च तस्य हस्तेष्टसिद्धयः दुःस्वप्रे बन्धने धीरे कान्तारे सागरे भये पठेत कवच राजेन्द्रं मन्त्रीं विद्यानिधिं प्रिये सर्वं तत्प्रशमनं याति भयं कवचपाठनात् रजः तमो रूपं घोरकवचं पठेत् वाञ्छितं मनसा यत्तत् तत्प्राप्नोति साधकः कुम्कुमेन लिखित्वा च भुजतौ चिरवो शिवे केवलेन सुभक्षेश्च धारयेन् मूर्धेन वा भुजे यद्दिष्टं भवेत् तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्य लक्ष्मी वृद्धिं संशयः जपेच्चाघोरविद्यां यो विना नेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मुनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशी अघोषकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं शव्योनिवत् अघोरेभ्योऽत घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ अघोरो मे शिवः पातु श्रीमे घोरो ललाटकं श्रींघोरो मे वतां नेत्रे क्लींघोरे मे वताच्छति स्वतरेभ्यो वाताङ्गडोक्षि नानां पातु सर्वतः शं मुखं पातु मे सर्वो घोरः सर्वो वाताङ्गमण्डलं घोरेश्च मे ताति स्कन्धो हस्तो ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वो प्रज्वलरूपेभ्यो नाभिं मे घोररुभृत् शीर्षं मे शूलपाणिश्च कुह्यं रुद्रः सदावतु कटिं मे मृतमूर्तिश्च मेणे व्यानीलकण्ठकः उरुचन्द्रजटः पातु पातु मे त्रिपुरान्तकः जङ्गे त्रिलोचनः पातु गुल्फो याज्ञरूपवान् अघोरोघ्री च मे पातु पातु मे घोरभैरवः पादादिमूर्धपर्यन्तं घोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान् मे घोरभैरवः प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः आग्नेयामग्निरव्यानां नैऋत्यां नित्यचेतनः वाव्यां रुद्ररूपो व्यादैशान्यां कालनाशनः ऊर्ध्वो व्यादुर्धरेताश्च पाताले परमेश्वर दद्दिशो सदपायाद् देवः कालाग्निरुद्रकः अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः जलार्धो वा मुखः पातु पथि मां शङ्करोऽवतु निश्चलं योगध्येयो व्याद् दश्यन्तं वायुरुभृत् ग्रहे सर्वः सदा पातु बहिः पायावृषध्वजः सर्वतः सर्वदा पातु मां घोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि धूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽत घोरेभ्य वातान् मां घोरभैरवः घोरघोरतरेभ्यो मां पायान् मन्मथशङ्करे सर्वतः सर्वेभ्यो भोजनावसरे वतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वतः सर्वदा कालं सर्वाङ्गं सर्वभीतिषु हम यम रम लं वम शं शं क्षं हम लं शः घोरकः
अघोरास्त्राय फट् पातु अघोरो मां स्वभैरवः विस्मारितं च यतिस्थानं स्थलं यन्नाम वर्जितं तत्सर्वं मां घोरो व्यान् मामथा घोरः सभैरवः भार्यान् पुत्रान् सुहृद्यर्गान् कन्यां यदस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याथश्च घोरकः अघोरेभ्योऽत घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सः शं पातु नित्यं मां श्री अघोरकः इदिदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदात्म्यं वाच्यं च कवचं गुह्यमीश्वरी अपृष्टव्यं स्तोत्रव्यं दिशाहीनेन मन्त्रिणाम् अधिशीताय शिष्याय पुत्राय शरजन्मने न दात्वयं न स्तोत्रवैमीत् याज्ञां मामकां शृणुः परं श्रीमहीमानं च शृणु चाक्षुषुवर्णमः अधीक्षितो यदा मन्त्री विद्याग्रधनुः पठेदिदं शदीशित् इति गेयो मान् त्रिकः साधकोत्तमः यः पठेन् मनसा तस्य रात्रे ब्रह्ममुहूर्तके पूजाकाले निशीते च तस्य हस्तेष्टसिद्धयः दुःस्वप्रे बन्धने धीरे कान्तारे सागरे भये पठेत कवच राजेन्द्रं मन्त्रीं विद्यानिधिं प्रिये सर्वं तत्प्रशमनं याति भयं कवचपाठनात् रजः स्तवतमो रूपं घोरकवचं पठेत् वाञ्छितं मनसा यत्तत् तत्प्राप्नोति साधकः कुम्कुमेन लिखित्वा च भुजतौ चिरवो शिवे केवलेन सुभक्षेश्च धारयेन् मूर्धेन वा भुजे यद्दिष्टं भवेत् तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्य लक्ष्मी वृद्धिं संशयः जपेच्चाघोरविद्यां यो विना नेनैव वर्मणा तस्य विद्या जपं हीनं तस्मात् धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मुनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशी अघोषकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं शव्योनिवत् अघोरेभ्योऽत घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ अघोरो मे शिवः पातु श्रीमे घोरो ललाटकं श्रींघोरो मे वतां नेत्रे क्लींघोरे मे वताच्छति स्वतरेभ्यो वाताङ्गडोक्षि नानां पातु सर्वतः शं मुखं पातु मे सर्वो घोरः सर्वो वाताङ्गमण्डलं घोरेश्वमेताति स्कन्धो हस्तो ज्वलन्नमोऽवतु ज्वलनः पातु मे वक्षः कुक्षिं प्रज्वलरुद्रकः पार्श्वो प्रज्वलरूपेभ्यो नाभिं मे घोररुभृत् शीर्षं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु कटिं मे मृतमूर्तिश्च मेणे व्यानीलकण्ठकः उरुचन्द्रजटः पातु मे त्रिपुरान्तकः जङ्गे त्रिलोचनः पातु गुल्फो याज्ञरूपवान् अघोरोघ्री च मे पातु मे घोरभैरवः पादादिमूर्धपर्यन्तं घोरात्मा शिवोऽवतु शिरसः पादपर्यन्तं पायान् मे घोरभैरवः प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु सन्ध्यायां च महाकालो निशायां कालभैरवः अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत् पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे पश्चिमे सामवेदो व्यादुत्तरे अथर्ववेदकः आग्नेयामग्निरव्यानां नैऋत्यां नित्यचेतनः वाव्यां रुद्ररूपो व्यादैशान्यां कालनाशनः ऊर्ध्वो व्यादुर्धरेताश्च पाताले परमेश्वर दद्दिशो सदपायाद्
देवः कालाग्निरुद्रकः अग्निर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः जलार्दो वा मुखः पातु पथि मां शङ्करोऽवतु निश्चलं योगध्येयो व्याद् दश्यन्तं वायुरुभृत् ग्रहे सर्वः सदा पातु बहिः पायावृषध्वजः सर्वतः सर्वदा पातु मां घोरोऽथ घोरकः रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि धूते मारिभये राष्ट्रे प्रलये वादिनाकुले अघोरेभ्योऽथ घोरेभ्यः वातान् मां घोरभैरवः घोरघोरतरेभ्यो मां पायान् मन्मथशङ्करे सर्वतः सर्वेभ्यो भोजनावसरे वतु नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः सर्वतः सर्वदा कालं सर्वाङ्गं सर्वभीतिषु हं यं रं लं वं शं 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 हं लं शः घोरकः अघोरास्त्राय फट् पातु अघोरो मां स्वभैरवः विस्मारितं च यत्स्थानं स्थलं यन्नाम वर्जितं तत्सर्वं मां घोरो व्यान् मामथा घोरः सभैरवः भार्यान् पुत्रान् सुहृद्यर्गान् कन्यां यदस्तु मामकं तत्सर्वं पातु मे नित्यम् अघोरो माथ घोरकः स्नाने स्तवे जपे पाठे होमे व्याथश्च घोरकः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं सः शं पातु नित्यं मां श्री अघोरकः इदिदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम् अदात्म्यं वाच्यं च कवचं गुह्यमीश्वरी अपृष्टव्यं स्तोत्रव्यं दिशाहीनेन मन्त्रिणाम् अधिशीताय शिष्याय पुत्राय शरजन्मने न दात्वयं न स्तोत्रवैमीत् याज्ञां मामकां शृणुः परं श्रीमहीमानं च शृणु चाक्षुषुवर्णमः अदीक्षितो यदा मन्त्री विद्याग्रधनुः पठेदिदं शदीशित् इति ज्ञेयो मान्त्रिकः साधकोत्तमः यः पठेन् मनसा तस्य रात्रे ब्रह्ममुहूर्तके पूजाकाले निशीते च तस्य हस्तेष्टसिद्धयः दुःस्वप्रे बन्धने धीरे कान्तारे सागरे भये पठेत कवच राजेन्द्रं मन्त्रीं विद्यानिधिं प्रिये सर्वं तत्प्रशमनं याति भयं कवचपाठनात् रजः स्तवतमो रूपं घोरकवचं पठेत् वाञ्छितं मनसा यत्तत् तत्प्राप्नोति साधकः कुम्कुमेन लिखित्वा च भुजतौ चिरवो शिवे केवलेन सुभक्षेश्च धारयेन् मूर्धेन वा भुजे यद्दिष्टं भवेत् तत् साधको लभते चिरात् यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे विद्याकीर्तिर्धनारोग्य लक्ष्मी वृद्धिं संशयः जपेच्चाघोरविद्यां यो विना नेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत् अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मुनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः इति श्रीदेवदेवेशी अघोषकवचं स्मरेत् गोप्यं कवच राजेन्द्रं गोपनीयं शव्योनिवत् इति श्री अघोरकवचं सम्पूर्णम्।